ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वरप्रकरणं पठन्तः स्मः। अत्र स्वरप्रकरणेपि समासस्वरप्रकरणम् अस्माभिः पठ्यमानं वर्तते। अस्य समासस्वरप्रकरणस्य षष्ठः पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः। अत्र पाठे सर्वादौ तत्र अस्माभिः विगतपाठे आरब्धस्य शज्या वमकन् पापवत्सु भावे कर्मधारये इत्येतस्य सूत्रस्य प्रत्युदाहरणविचारः कृतः। श्रेत्यादि किं गमनशोभनं भावे किं गम्यते अनेन इति गमनं श्रेयः गमनश्रेयः कर्मेति किं षष्ठी समासे मा भूत् इति पठितं। ततः तत्र अग्रिमं सूत्रं पठितं कुमारश्च। तत्र कर्मधारये पूर्वपदभूतस्य कुमारशब्दस्य प्रकृतिस्वरः भवति इति तस्य अर्थः पठितः। ततः अग्रिमं सूत्रं पठितम् आदिः प्रत्ययनसि कुमारस्य आदिरुदात्तः प्रत्ययनसि परे कर्मधारये। गतसूत्रस्य उदाहरणं तु कुमारश्रवण इति पठितं। कुमारशब्दः अन्तोदात्तः भवति इति चोक्तम्। आदिः प्रत्ययनसि इत्यस्य सूत्रार्थः दृष्टः। ततः प्रतिगतम् एनः अस्यति प्रत्ययनाः। प्रत्ययनस् इति शब्दस्य अर्थः पठितः। उदाहरणं तु प्रकृते कुमारप्रत्ययनाः इति पूर्वपदप्रकृतिस्वरयुक्तं दृष्टम्। ततः अग्रिमं सूत्रं पठितं पूगेष्वन्यतरस्य इति। अस्य अर्थः दृष्टः। तत्र मूले उक्तं पूगाः गुणाः तेषु उक्तं वा इति। कुमारजीमूताः आदौ कुमारजातकः ततः कुमारजीमूताः ततः उक्तम् आद्युदात्तत्वाभावे कुमारश्च इत्येव भवति। ततः सूत्रं पठितम् इगन्तकालकपालभगालशरावेषु द्विगौ येषु परेषु पूर्वं प्रकृत्या पञ्चारत्नयः प्रमाणम् अस्य पञ्चारत्निः दशमासान् भूतो दशमास्यः पञ्चमासान् भूतः पञ्चमास्यः तमधीष्ट इत्यधिकारे द्विगोर्यप् क्व पञ्चमास्यः दशमास्यः इत्यादिषु इति भावः। पञ्चकपालः पञ्चभगालः पञ्चशरावः नृसङ्ख्यायाः इति पञ्चञ्शब्दः आद्युदात्तः। इगन्तादिषु किं पञ्चाश्वः द्विगौ किं परमारत्निः इति। इमानि तत्र उदाहरणानि दृष्टानि। तदनन्तरम् अस्माभिः सूत्रं पठितं बह्वन्यतरस्यां बहुशब्दस्तथा वा नाम पूर्वपदप्रकृतिस्वरः स्वरत्वं तस्य भवति इति। बहुमास्यः बहुकपालः बहुशब्दोऽन्तोदात्तः तस्य यणि सति उदात्तस्वरितयोः इति भवति। दिष्टिवितस्त्योश्च एतयोः परतः पूर्वपदं प्रकृत्या वा द्विगौ पञ्चदिष्टिः पञ्चवितस्तिः एतद् उदाहरणद्वयमत्र दृष्टं। ततः अग्रे सूत्रं पठितं सप्तमे सिद्धशुष्कपक्वबन्धेष्वकालात् अकालवाचि सप्तम्यन्तं प्रकृत्या सिद्धादिषु साङ्काश्यसिद्धः साङ्काश्ये त्रिण्यान्तः नमणे प्रत्यान्तः। ततः आतपशुष्कः भ्राष्ट्रपक्वः भ्राष्ट्रेति ष्ट्रन्नन्तः चक्रबन्धः
चक्रशब्दोऽन्तोदात्तः अकालात् किं पूर्वाह्णसिद्धः कृत्स्वरेण बाधितः सप्तमी स्वरः प्रतिप्रसूयते। ततः अग्रिमं सूत्रं पठितं परिप्रत्युपापा वर्जमाना होरात्रावयवेषु इति। तत्र एते प्रकृत्या वर्जमानवाचिन्यहोरात्रावयवाचिनि चोत्तरपदे नाम प्रकृत्या भवन्ति, नाम पूर्वपदप्रकृतिस्वरः अत्र भवति इति अत्र उच्यते। ततः परित्रिगर्तं दृष्टो देवः प्रतिपूर्वाह्नं वर्जमानवाचिनि उत्तरपदे परतः परित्रिगर्तम् इति उदाहरणं दृष्टं। तत्र पूर्वपदप्रकृतिस्वरत्वं च अवगतं। ततः प्रतिपूर्वाह्नम् इत्यत्र च प्रति इत्येत नाम अत्र कालवाची शब्दे परतः न अह्नः अवयववाचिनि उत्तरपदे परतः प्रति इत्येतस्य तत्र पूर्वपदप्रकृतिस्वरत्वं दृष्टं, प्रकृतिस्वरत्वं दृष्टम्। इतः अग्रे अन्यानि उदाहरणानि अस्य सूत्रस्य द्रष्टव्यानि वर्तन्ते। ततः पूर्वं गतपाठस्य अन्ते व्याख्यापङ्क्तयः याः पठिताः ताः सकृत् पश्यामः। परिप्रत्यु उपापाः एते किमुक्तमग्रे प्रकृत्या स्युः। परित्रिगर्तम् इति त्रिगर्तं वर्जयित्वेत्यर्थः। अपपरिवर्जने इति कर्मप्रवचनीयसंज्ञा। पञ्चम्यपाङ् परिभिः इति पञ्चमी। अपपरिबहिरञ्जवः पञ्चम्या इत्यव्ययीभावः। प्रतिपूर्वाह्नम् इति अह्नः पूर्वो भागः पूर्वाह्नः। अह्नोह्न एतेभ्यः इत्यह्नादेशः। अह्नो दन्तात् इति णत्वं पूर्वाह्नं प्रति लक्षणेनाभिप्रति आभिमुख्ये इत्यव्ययीभावः। सम्यक् इति इमाः व्याख्यापङ्क्तयः अथवा एतावत् पर्यन्तं वयं व्याख्याभागं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे षष्ठः पाठः समासस्वरप्रकरणस्यास्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे समासस्वरप्रकरणस्यास्य सप्तमः पाठः आरभ्यते। तत्र तदेव परिप्रत्युपापेत्यादिसूत्रस्य अन्येषाम् उदाहरणानां विषये अधुना चर्चा क्रियते। तत्र अग्रिमम् उदाहरणं भवति उपपूर्वाह्नम् इति। तत्र प्रकृतेपि उप इति पूर्वपदं भवति। पूर्वाह्नम् इति अह्नः अवयववाचकं पदं भवति। अह्नः तत् अवयवः भवति। सूत्रार्थे उक्तं खलु अहोरात्रावयववाचिनि। अतः प्रकृते व्याख्याता कथयति पूर्वाह्नस्य समीपम् अव्ययं विभक्ति इत्यादिना सामीप्ये अव्ययीभावः। सामीप्यार्थे अयमव्ययीभावः अत्र भवति। उपपूर्वरात्रम् इदानीं परतः रात्रेः अवयववाची शब्दः यदि भवति तदा व्यवस्था उच्यमाना वर्तते। रात्रेः पूर्वो भागः पूर्वरात्रः। अहस्रवैकदेशसङ्ख्यातपुण्याच्च रात्रेः पूर्वं पठितं खलु। इत्यत्र रात्रान्हाः पुंसि इति पुंस्त्वं। पूर्वं रात्रस्य समीपम् उपरात्रं। तर्हि उपपूर्वरात्रम् इत्यत्रापि पूर्वपदप्रकृतिस्वरः भवति।
अपि उपपूर्वाण्णं तदेव अत्र पूर्वं पठितं खलु उपसर्गाश्चाभिवर्जम् अभि एतत् त्यक्त्वा अभि एतम् उपसर्गं त्यक्त्वा अन्ये उपसर्गाः आद्युदात्ताः भवन्ति समासस्य इत्यनेन स्वरेण अन्तोदात्तत्वं प्राप्तं परन्तु प्रकृतसूत्रेण तत्र पूर्वपदस्य एव उदात्तता पूर्वपदप्रकृतिस्वरः भवति ततः शेषनिघातः ततः तदेव नाम उदात्तस्य उदात्तादनुदात्तस्य स्वरितः स्वरितात् संहितायाम् अनुदात्तानामिति प्रचयः च अवगन्तव्यः भवति उपसर्गाः आद्युदात्ताः इति मूले अपि उच्यमानमस्ति खलु ततः पूर्वम् एकम् उदाहरणम् इतोपि कथयति अपत्रिगर्तम् इति पूर्वं किम् उदाहृतं परित्रिगर्तम् एवं खलु ततः पूर्वं व्याख्यायां किमुक्तं रात्राह्नाः इति पुंस्त्वम् इत्युक्त्वा ततः पूर्वं रात्रस्य समीपम् उपपूर्वरात्रम् इत्येतस्य विषये कथयति परन्तु द्विधा विग्रहम् उक्तवान् वा पुनः पश्यामः आरम्भात् व्याख्यायां रात्रेः पूर्वभागः पूर्वरात्रः अस्तु नाम अत्र हस्रवैकदेशसङ्ख्यातपुण्याचरात्रेः इत्यनेन समासान्तः टच् प्रत्ययः भवति रात्राह्नाः पुंसि इत्यनेन पुंस्त्वं भवति किञ्च ततः विग्रहः क्रियते सत्यं पूर्वं रात्रस्य समीपम् उपपूर्वरात्रम् इति समासव्यवस्था तदेव नाम अव्ययं विभक्ति इत्यनेन अव्ययीभावसमासः प्रकृते वर्तते इति पूर्वदेव समासविग्रहव्यवस्था अत्र द्रष्टव्या इति व्याख्याता सरलेन विग्रहेण अत्र कथयन् अस्ति सम्यक् ततः उपसर्गाः आद्युदात्ताः व्याख्याता कथयति उपसर्गाः आद्युदात्तानि पूर्वपदानि कथं तद् उक्तमेव अग्रे बहुव्रीहि तत्पुरुषयोः सिद्धत्वात् अव्ययीभावार्थमिदं कथयति सिद्धत्वादिति बहुव्रीहौ प्रकृत्या पूर्वपदम् इति एवं खलु अग्रे तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमाना व्यद्वितीया कृत्याः इत्यनेन आभ्याम् अत्र सिद्धिः जायते तथापि अव्ययीभावार्थमिदं नाम अव्ययीभावे अपि एषा व्यवस्था भवतु तदर्थम् अयं योगः आरब्धः परिप्रत्युपाप इति इत्यादिः योगः तत्र कृतः इति व्याख्याताग्रे कथयति ननु किं पुनः कारणम् अपपर्योरेव वर्ज्यमान उदाहृतः नेतरयोः इत्यतस्तत्राह नाम वर्ज्यमानत्वे परतः तत्र अपि च परि एतद्वयमेव खलु स्वीकृतम् अन्येपि सन्ति खलु परन्तु तत्र उपसर्गाः प्रति अस्ति उप अस्ति तदादाय कुतः नारब्धम् इति चेत् तत्र विचारः अधुना करिष्यते ततः पूर्वम् अपत्रिगर्तम् इति अस्ति खलु अत्र वर्ज्यमाने त्रिगर्ते परतः अप इत्येतस्य पूर्वपदप्रकृतिस्वरत्वं भवति अतः तदादाय तद्दृष्ट्वा अपि अत्र अयं पूर्वपक्षः उच्यमानः वर्तते कः नाम अपपर्योः एव वर्ज्यमाने उदाहृतः प्रयोगः इति अध्याहृत्य अवगन्तव्यं नेतरयोः अन्यौ यौ उपसर्गौ स्तः तयोः सतोः तु उदाहरणं न कृतम् अतः कथयति अपपर्योरिति मूले पश्यन्तु अपपर्योरेव वर्ज्यमानम् उत्तरपदम् ततश्च किमुक्तं तयोः एव वर्ज्यमानार्थत्वात् अहोरात्रावयवाः अपि वर्ज्यमानाः एव तयोः भवन्ति इति उच्यते नाम एतदुपसर्गद्वयं यद् वर्तते तदेव वर्ज्यमानार्थत्वं भजते अतः अहोरात्रावयवाः पूर्वपदत्वेन ये यत्र शब्दाः गृहीताः वर्तन्ते
ते अपि वर्ज्यमानः एव तयोः भवन्ति इति कृत्वा अन्ययोः उपसर्गयोः तत्र वर्ज्यमानत्वं न भवति इति भावः। व्याख्याता अत्र इतोपि स्पष्टं करोति। तेन त्रिगर्तं वर्जयित्वा इत्यर्थे उपत्रिगर्तं प्रतित्रिगर्तम् इति न भवति। यतः तयोः उपसर्गयोः सा अर्थविषयिणी शक्तिरेव नास्ति। ननु पूर्वाह्नं पूर्वरात्रं वर्जयित्वा इत्यर्थे अपपूर्वाह्नं परिपूर्वाह्नम् अपपूर्वाह्नं अपपूर्वरात्रं परिपूर्वरात्रम् अहोरात्राद्यवयवाः अपपर्योः कस्मान् नोदाह्रियन्ते इति शङ्कया आह इत्याशङ्क्याः इति आशङ्क्य कथयति। अहोरात्रावयवाः मूले अहोरात्रावयवाः अपि वर्जमानः एव तयोर्भवन्ति। वर्जमानः इति व्याख्याता वदति वर्जमानग्रहणेनैव सिद्धत्वात् पृथगुदाहृताः इत्यर्थः। नाम तत्र अपपूर्वाह्नं परिपूर्वाह्नम् अपपूर्वरात्रम् परिपूर्वरात्रम् इत्येवं रीत्या उदाहरणानि न भवन्ति इति। कुतः तद् अत्र अभिप्रायः एषः एव अस्ति। नाम तत्तदुपसर्गस्य वर्ज्यमानत्वे सा शक्तिः न भवति अथवा तस्मिन् अर्थे सः न प्रयुज्यते इति कृत्वा यथा यथं यथा योग्यम् एव तत्र उदाहृतं वर्तते इति भावः। समीचीनम् इति उदाहरणस्य उदाहरणगतं रहस्यं प्रकृते उक्तं। सम्यक्। ततः अग्रिमं विचारम् अत्र पश्यामः। व्याख्याता तु कथयति वर्जेति किमिति, परन्तु मूले अस्ति किं वर्ज्येति किं वर्ज्यमानाहोरात्रावयवेषु किं नाम इति कुतः उच्यते का पत्तिः इति। तर्हि तत्र कथ्यते अग्निं प्रति प्रत्यग्नि लक्षणेनाभिप्रतियाभिमुख्ये इति अव्ययी भावः। सम्यक्। प्रकृते वर्ज्यमानार्थः नास्ति। अग्निं प्रति इति विग्रहे तत्र प्रत्यग्नि इति रूपं साध्यते। अतः प्रकृते लक्षणेनाभिप्रतियाभिमुख्ये इत्यनेन समासः वर्तते। प्रकृते वर्ज्यार्थः नास्ति इति कृत्वा प्रत्यग्नि इत्यत्र पूर्वपदप्रकृतिस्वरः न भवति, अपि तु समासस्य इति अन्तोदात्तता एव भवति इति भावः। सम्यक्। इति एतावान् विशेषः एतत् सूत्रगतः भवति। सम्यक्। अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र व्याख्याता तु उदाहरणे एव चिन्तनं करोति, उदाहरणे एव चिन्तनम् आरभते। परन्तु तत्र वयं मूलसूत्रं पश्यामः। तत्र सूत्रं भवति राजन्यबहुवचनद्वन्द्वेन्धकवृष्णिषु इति। सूत्रस्य पदच्छेदः अत्र ज्ञेयः। तत्र राजन्यबहुवचनद्वन्द्वे इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। ततः तत्र अन्धकवृषणिषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। तत्र राजन्यानि चैतानि बहुवचनानि राजन्यबहुवचनानि। राजन्यबहुवचनानां द्वन्द्वः राजन्यबहुवचनद्वन्द्वः तस्मिन् राजन्यबहुवचनद्वन्द्वे एवं विग्रहः कर्तव्यः भवति। बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदम् इति एतत् पदद्वयम् अनुवर्तते।
सम्यक्। ततः सूत्रार्थः द्रष्टव्यः। मूले कथयति पश्यन्तु। राजन्यवाचिनां बहुवचनान्तानां अन्धकवृष्णिषु वर्तमाने द्वन्द्वे पूर्वपदं प्रकृत्या भवेत् इति, पूर्वपदं प्रकृत्या भवति इति। एवं खलु? नाम अत्र अन्धकवंशः तद्धितेषु अस्माभिः श्रुतः, वृष्णिवंशः अपि तद्धितेषु श्रुतः अथवा ऐतिह्यश्रुतः स्यात्। एवं खलु? अनयोः द्वयोः अर्थयोः विद्यमानः यः राजन्यवाचकः शब्दः बहुवचनान्तः तत्रापि द्वन्द्वसमासयुक्तः, तत्र यत् पूर्वपदं तस्य प्रकृतिभावः भवति इति उदाहरणे इतोपि स्पष्टी भविष्यति। श्वाफल्कचैत्रकाः इत्यस्ति। तर्हि अत्र श्वाफल्काश्च चैत्रकाश्च इति अस्ति। सम्यक्। श्वाफल्कचैत्रकाः इति विगृह्यते। व्याख्याता तु कथयति श्वाफल्कचैत्रकाभ्याम् अपत्ये यण् खलु। वस्तुतः श्वाफल्कचैत्रकाभ्याम् इति न भवति खलु। तत्र एषः शेखरकारः कथयति अन्धकवृष्णीनां राजन्यत्वात् अव्यभिचारादित्यर्थः। अस्तु, भवतु। नाम राजन्यग्रहणं कुतः कृतं वर्तते तत्र चर्चां करोति। सा चर्चा तु अस्माभिरपि करिष्यते। आम्, प्रकृते पश्यामश्चेत् आम्, व्याख्याता कथयति श्वाफल्कचैत्रकाभ्याम् अपत्ये अण्, तथा अपेक्षा अस्ति वा? यतः श्वफल्क् इति शब्दात् वयं तत्र अणि सति श्वफल्कस्य अपत्यम् इत्येतस्मिन् अर्थे श्वाफल्क् इति रूपं साधयामः, वा न वा? एवञ्च चैत्रकाः इत्यत्रापि नाम पृथक् पृथक् सिद्धिः चैत्रकाः इति चेत् आदौ चैत्रशब्दः साधनीयः भवति, ततः तत्र प्रत्ययान्तरं द्रष्टव्यं भवति। अतः उभयोः प्रकृते समासः क्रियते। श्वाफल्कचैत्रकाः, श्वाफल्क् इति यः शब्दः वर्तते सः अण्णन्तः वर्तते, नाम अपत्यार्थकः तत्र अण् इति प्रत्ययः कृतः वर्तते। सम्यक्। तर्हि अण् इति प्रत्ययः चेत् उदात्तः, शब्दस्य अन्ते भवति इति कृत्वा अन्तोदात्तता अत्र लभ्यते। एवं खलु। आद्युदात्तश्च विशेषेण अन्यद् विधानं तु द्रष्टव्यं स्वरस्य। अन्तोदात्तता अस्ति इति तु अस्ति। सम्यक्। ततः समासस्य इत्यनेन प्रकृते अन्तोदात्त नाम समासस्य अन्तोदात्तस्वरः प्राप्तः, परन्तु तत्र श्वाफल्क इत्यत्र ककारात् परतः यः उदात्तः वर्तते तस्य प्रकृतिभावः भवति पूर्वपदप्रकृति स्वरविधानसामर्थ्यात्। अतः ककारात् परतः अकारः उदात्तः भवति। ततः शेषनिघातः जायते। ततः चकारात् परतः ऐकारः तत्र उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितः सम्पद्यते। ततः नाम स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः भवति। सम्यक्। अतः प्रकृते बहुवचनान्तता वर्तते, राजन्यवाचित्वं वर्तते, नाम क्षत्रियवाचकत्वम् अस्य शब्दस्य वर्तते। अन्धकवृष्णिषु परस्परं प्रकृते द्वन्द्वः जातः वर्तते, नाम अन्धकवंशवाचिनां वृष्णिवंशवाचिनां च प्रकृते द्वन्द्वः जातः वर्तते। अस्मिन् द्वन्द्वे पूर्वपदं प्रकृत्या भवति, प्रकृतिभावः भवति इति अस्माभिः दृष्टम्। सम्यक्। किमुक्तं तत्र? नाम अन्धकवृष्णु वर्तमाने द्वन्द्वे
नाम तत्र पूर्वपदम् अन्धकवाचकं परतः वृष्णिवाचकम् अपेक्षितम् इति न। कदाचित् अन्धकवंशीयानामेव मिथः समासः, वृष्णिवंशीयानामेव मिथः च समासः इति तत्र अवगन्तव्यं भवति। सम्यक्। अग्रिमम् उदाहरणं पश्यामः। श्रीनिवासुदेवाः, एवं खलु? तर्हि अत्र शिनयश्च वासुदेवाश्च इत्येवं द्वन्द्वः भवति। मूले कथयति शिनिराद्युदात्तः लक्षणया तदपत्ये वर्तते। व्याख्याता कथयति वहि श्रीश्रूयुदृग्लाहात्वारिभ्यो नित् इति सूत्रेण बाहुलकात् झीङोऽपि निः, नाम शीङ् धातोः नि प्रत्ययः भवति, निः इति प्रत्ययः भवति, तस्य नित्वं ह्रस्वत्वं चेति। नित्वं भवति चेत् आद्युदात्तत्वं केन नित्यादिर्नित्यम् इत्यनेन। अतः तत्र शिनि इत्यत्र शकारात् परतः विद्यमानः यः इकारः वर्तते सः उदात्तः भवति। समासस्य इत्यनेन अन्तोदात्तता समासस्य प्राप्ता भवति, परन्तु प्रकृते पूर्वपदप्रकृतिस्वरत्वेन शकारात् परतः इकारः उदात्तः। ततः सर्वस्यापि स्वरस्य तत्र अनुदात्तविधानम् अनुदात्तं पदमेकवर्जम् इत्यनेन भवति। ततः नकारात् परतः इकारः उदात्तादनुदात्तस्य स्वरितः इति स्वरितत्वं प्राप्नोति। ततः शेषनिघातः क्षन्तव्यः। स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन तत्र नाम एकश्रुतिः भवति, प्रचयो भवति। सम्यक्। अग्रे कथयति राजन्येति किं द्वैप्यभैमायनाः इत्यस्ति। नाम क्षत्रियवाचकत्वम् अपेक्षितम् उक्तं खलु, तत्र राजन्यवाचिनाम् इति, तस्य अत्र अपेक्षा अस्ति। समीचीनं। ततः तत्र द्वैप्यभैमायनः इत्यत्र तथा नास्ति। व्याख्याता कथयति आम् द्वीपादनुसमुद्रण्यै द्वैप्यशब्दः साधितः खलु तद्धितेषु। ततः तद् मूले कथयन् अस्ति खलु द्वैप्या इति, द्वीपे भवाः द्वैप्याः। भैमायनः इत्यत्र रूपसिद्धिं कथयति मूले। व्याख्याता च इङ्गितं करोति तत्र भैमेः अपत्यम् इति। भैमेः अपत्यं युवा भैमायनः कथयति। भीमस्य अपत्यम् अत इञ भैमिः इति सिद्ध्यति, तदन्तात् वृद्धाच्छः क्व भैमायनः इति खलु। तथा नास्ति खलु। भैमेः अपत्यं युवा भैमायनः। अत्र तु भैमे एतस्मात् फक् प्रत्ययः युवार्थकः भवति खलु। अतः व्याख्याता कथयति भीमस्य अपत्यम् अत इञ तदन्तात् वृद्धाच्छः इति चिन्तनीयं, नितरां चिन्तनीयम्। यतः छ प्रत्ययः यदि स्यात् तर्हि तु तत्र आयन् इति क्षन्तव्यम्। आयन् इति न श्रूयेत किल, ईय इति श्रूयेत, भैमीय इति। अग्रे कथयति ननु राज्ञः अपत्ये, अग्रे भिन्नः विचारः आरभ्यमाणः अस्ति वा। सत्यम्। इति चिन्तयामि। अस्तु, तर्हि सद्यः तदेव द्वैप्यभैमायनः नाम अत्र राजन्यबहुवचनद्वन्द्वः नास्ति। राजन्यभिन्नवाचकाः एते शब्दाः, एतौ शब्दौ भवतः कौ द्वैप्य इति भैमायन इति च। अतः प्रकृते तत्र यः समासः भवति कः द्वैप्यभैमायनाः इति, यद्यपि बहुवचने अस्ति तथापि
राजन्यकोटौ अनयोः अन्तर्भावः न भवति इति कृत्वा प्रकृते पूर्वपदप्रकृतिस्वरः न भवति, अपि तु समासस्य इत्यनेन अन्तोदात्तता एव भवति, ततः शेषनिघातः च भवति। एवं खलु। अग्रे कथयति व्याख्याता, ननु राजन्यग्रहणविषये कथयन् अस्ति खलु। ततः पूर्वं मूले एका पङ्क्तिः अस्ति, अन्धकवृष्णयः एते न तु राजन्याः इति। नाम अन्धकवृष्णयः वर्तन्ते, परन्तु राजन्याः नाम क्षत्रियाः न वर्तन्ते। अन्धकवंश्याः वृष्णिवंश्याः तु सन्ति, अस्तु, परन्तु राजन्याः क्षत्रियाः न सन्ति इति कृत्वा प्रकृते पूर्वपदप्रकृतिस्वरः न भवति, अपि तु समासान्तस्वर एव भवति इति भावः। सम्यक्। अग्रे आम्, ननु च राज्ञः अपत्ये जातिग्रहणम् इति वचनात्, पूर्वमे एतद्वचनम् अस्माभिः पठितमस्ति तद्धितेषु। राजन्यशब्दः क्षत्रियजातिवचनः, सम्यक्। ततश्च द्वैप्यभैमायनाः इत्युक्तं प्रत्युदाहरणं, तेषामपि क्षत्रियत्वात् अतः राजन्यग्रहणम् इति। राजन्यग्रहणम् इत्यादि मूले द्रष्टव्यं। किं राजन्यग्रहणम् इह अभिषिक्तवंश्यानां क्षत्रियाणां ग्रहणार्थं नैते तथा। अभिषिक्तवंश्यानाम् इत्येतस्य कः अभिप्रायः पश्यामः। अन्धकवृष्णीनां क्षत्रियत्व अव्यभिचारात् राजन्यग्रहणमुक्तविशेषपरिग्रहार्थमिति भावः। नाम अभिषिक्तवंश्याः क्षत्रियाः भिन्नाः, अनभिषिक्तवंश्याः क्षत्रियाः भिन्नाः। नाम एवं स्यात्, कदाचित् अभिषिक्तवंश्याः क्षत्रियाः ये सन्ति तेषां सविधे भिन्नाः अधिकाराः, तैः युद्धादिकं कर्तव्यं, विशिष्टा व्यवस्था द्रष्टव्या। अनभिषिक्तक्षत्रियाः ये सन्ति ते कदाचित् भिन्नाः भवन्ति, तेषां सविधे युद्धादि करणाय अधिकारः अथवा व्यवस्था न स्यात्। अतः उभयोः कश्चन प्रकृते भेदः वर्तते। व्याख्याता तु कथयति तेषामपि क्षत्रियत्वात् अतः नैव किमुक्तम्, अन्धकवृष्णीनां क्षत्रियत्व अव्यभिचारात् राजन्यग्रहणम् उक्तविशेषपरिग्रहार्थम् इति भावः। उक्तानां विशेषतया परिग्रहणार्थं वर्तते इति। परन्तु मूले तु नाम कथयति तद् अभिषिक्तवंश्यानां क्षत्रियाणामेव ग्रहणार्थम् इति। तेन अनभिषिक्ताः ये वर्तन्ते, तर्हि अभिषिक्त नाम येषाम् अभिषेकः जातः वर्तते इति वा अर्थः ग्राह्यः, अथवा भिन्नार्थः अत्र ग्राह्यः इति द्रष्टव्यं, चिन्तनीयम्। इतोपि स्पष्टतार्थं नाम ऐतिह्यदृष्ट्यापि द्रष्टव्यं यत् उभयविधक्षत्रिययोः प्रकृते कः भेदः, कः व्यत्यासः इति भावः। समीचीनम्। अग्रे प्रत्युदाहरणं। ततः अग्रे मूले कथयति नैते तथा, नाम एते तथा न वर्तन्ते के द्वैप्यभैमायनाः इति भावः। अग्रे कथयति बहुवचनं किं सङ्कर्षणवासुदेवौ इति अस्ति। अत्र सर्वविधापि योग्यता अस्ति। राजन्यवाचित्वम् अस्ति, अपि च अन्धकवृष्णित्वं वर्तते, द्वन्द्वः च वर्तते, तथापि प्रकृते बहुवचनं नास्ति, द्विवचनम् अस्ति इति कृत्वा प्रकृते उक्ता व्यवस्था नाम पूर्वपदप्रकृतिस्वरत्वं न भवति, परन्तु समासान्तस्वरव्यवस्थैव भवति इति भावः। इतोपि दलकृत्यम् उपस्थापयति। द्वन्द्वे किं वृष्णीनां कुमाराः वृष्णिकुमाराः इत्युच्यते। द्वन्द्वे इति कुतः उच्यते? प्रकृते द्वन्द्वः नास्ति, प्रकृते तु षष्ठी तत्पुरुषसमासः वर्तते, अतः प्रकृते पूर्वपदप्रकृतिस्वरत्वं न भवति, अपि तु समासस्य इति अन्तोदात्तता एव भवति।
ततः अन्धकवृषणिषु किं कुरुपञ्चालाः इत्युच्यते। अत्र बहुवचनान्तता वर्तते, द्वन्द्वः अस्ति, सर्वमस्ति, परन्तु अन्धकवृषणिवंशवाचकत्वम् अनयोः अत्र अस्य द्वन्द्वस्य नास्ति इति कृत्वा प्रकृते पूर्वपदप्रकृतिस्वरत्वं न भवति, अपि तु समासस्य इति अन्तोदात्तस्वर एव भवति इति विशेषः। समीचीनम्। ततः आम् इति एतावान् विषयः अत्र एतावान् विशेषः एतत् सूत्रगतः अत्र सम्पन्नः भवति। अग्रिमं सूत्रम् अधुना पठामः। तत्र मूले सूत्रं भवति संख्या इति। संख्या इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। राजन्यबहुवचनद्वन्द्वेन्धकवृषणिषु इत्यस्मात् सूत्रात् द्वन्द्वे इति अनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदम् इत्येतद्वयं च अनुवर्तते। सम्यक्। तत्र संख्यावाचि पूर्वपदं प्रकृत्या द्वन्द्वे इति तत्र सूत्रार्थः क्रियते, स्पष्टः एव अस्ति। तत्र व्याख्याता तु उदाहरति एकादशेति, परन्तु मूले मम पुस्तके 12, 13 इति दृश्यते, परन्तु पाठभेदः अस्ति। अत्र पुस्तकेषु अन्यत्र 11 इति अपि दृश्यते। सम्यक्। तर्हि सूत्रार्थः कः उक्तः? संख्यावाचि पूर्वपदं प्रकृत्या, प्रकृतिभावेन न पूर्वपदप्रकृतिस्वरत्वं भवति द्वन्द्वे। अग्रे व्याख्याता कथयति संख्यायाः अल्पीयस्याः इति एकशब्दस्य निपातः इति। एवं खलु द्वन्द्वः खलु प्रकृते भवति। एकादश इत्यत्र एकञ्च दश च अथवा एकश्च दश च, एवं खलु, अथवा एका च दश च, यथा एकादश इति संख्या तु समाना भवति खलु। वार्तिकमिदं वर्तते संख्यायाः अल्पीयस्याः, अस्याः पूर्वनिपातः भवति। समीचीनम्। अग्रे कथ्यते आन्महतः इत्यत्र आदिति योगविभागात् प्रागेव, योगविभागात् प्राग् एकादशभ्यः इति निर्देशाद्वा आत्वं, नाम तत्र उपायद्वयेन एक इत्यत्र ककारात् परतः यः अकारः वर्तते तस्य आत्वव्यवस्था उक्ता वर्तते। समीचीनम्। अग्रे कथयति इण्भीकापाशल्यतिमर्चिभ्यः कन् इति नित्वात् एकशब्दः आद्युदात्तः, नाम प्रकृते नित्स्वरकारणात् प्रकृते एक इति यः शब्दः वर्तते सः आद्युदात्तः भवति। तस्मात् कारणात् प्रकृते नाम समासस्य इति अन्तोदात्तता या प्राप्ता सा न भवति। संख्या इत्यनेन पूर्वपदप्रकृतिस्वरत्वं भवति। ततः नाम एकादश इत्यत्र ए इति यः वर्तते सः तत्र उदात्तः भवति इत्यादिर्नित्यं। ततः अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः इति ककारात् परतः आकारः स्वरितः भवति। ततः स्वरितासंहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः अथवा प्रचयः भवति। ततः अग्रे उदाहृतं 12। व्याख्याता कथयति ज्येष्ठनसङ्ख्यायाः इति आत्वं। सम्यक्। तत्र द्विशब्दः यः वर्तते सः अन्तोदात्तः, नाम भिषोन्तोदात्तः इत्येव व्यवस्था तत्र द्रष्टव्या। यदि व्यवस्थाविशेषः न दृश्यते तर्हि अत्रापि समासान्तस्वरः प्राप्तः भवति। ततः आत्वं तु व्याख्यात्रा उक्तमेव। ततश्च तत्र पूर्वपदप्रकृतिस्वरत्वं भवति। अतः द्वा इत्यत्र यः आकारः सः उदात्तः, ड इत्यत्र यः अकारः सः स्वरितः, उदात्तादनुदात्तस्य स्वरितः। ततः प्रचयः, शकारात् परतः अकारः एकश्रुतित्वं भजते।
अग्रे त्रयोदश इति अस्ति। व्याख्याता अपि तत्र विचारं करोति। मूले पश्यामः चेत् त्रयोदश त्रयसादेशः आद्युदात्तः निपात्यते। व्याख्याता कथयति त्रेस्त्रयः इति त्रय आदेशः आद्युत अन्तोदात्तः निपात्यते। तथा कथम् इति काशिकानुरोधेन उक्तम्। अग्रे कथयति वस्तुतस्तु त्रयोदश च मे इति लक्ष्यानुरोधात् आद्युदात्तः निपात्यते इति बोध्यं। परन्तु मूले मम सविधे तु पाठः यः अस्ति सः आद्युदात्तः इत्येव वर्तते। कदाचित् अस्माकं व्याख्यातुः सविधे मूले अन्तोदात्तः निपात्यते इति पाठः स्यात्, अतः सः एवं लिखितवान् स्यात् इति उह्यते। समीचीनं। तर्हि किं संख्यापूर्वपदत्वम् अस्ति, तदेव त्रय इति यः आदेशः वर्तते तस्य आद्युदात्तत्वं वर्तते। नाम अनुदात्तं पदमेकवर्जम् इति प्रवर्तते। उदात्तादनुदात्तस्य स्वरितः इत्यनेन यो इत्यत्र विद्यमानः ओकारः स्वरितः भवति। ततः अवशिष्टयोः द्वयोः स्वरयोः प्रचयः उदात्तादनुदात्तस्य स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन भवति इति भावः। समीचीनम्। अपि च सर्वत्र भवन्तः जानन्ति एव नान्ताः इमाः सङ्ख्याः। ततः अत्र षणान्ता षट् इति षट् संज्ञा भवति। षड्भ्यो लुक् इत्यनेन नित्य बहुवचनस्था विभक्तिः अत्र तत्र उदात्ता नाम लुकं प्राप्नोति। षड्भ्यो लुक् भवति इति भावः। ततः अस्मिन् सूत्रे तावानेव विशेषः। अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति। आचार्योपसर्जन। मूले पश्यामश्चेत् सूत्रं भवति आचार्योपसर्जनश्चान्ते वासी इति। तत्र आचार्योपसर्जनः इति प्रथमान्तं पदं भवति। प्रथमाविभक्तेः एकवचनान्तम् च इति अव्ययपदं भवति। अन्ते वासी इति तत्र प्रथमान्तमेव इदमपि पदं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। आम्, तत्र आचार्योपसर्जन इत्येतस्य विग्रहः द्रष्टव्यः। व्याख्याता कुर्वन् अस्ति। पश्यन्तु विग्रहम्। आचार्य उपसर्जनं यस्य आचार्योपसर्जनः। सम्यक्। अन्तेवासी इत्यस्यापि विग्रहं कथयति। अन्ते वसति इति अन्तेवासी शयवासवासिष्वकालात् इति सप्तम्याः अलुकु। नाम तत्र स्वोधातु प्रातिपदिकः इत्यनेन लुक् न भवति। शिष्यः छात्रः तस्मिन् अर्थे प्रयुज्यते। कथयति सूत्रे षष्ठी बहुवचनस्य स्थाने प्रथमैकवचनम् इति कथयति। षष्ठी बहुवचनस्य स्थाने प्रथमैकवचनं नाम व्यत्ययेन स्यात् इदम्। अस्तु। तदाह आचार्योपसर्जनान्ते वासिनां द्वन्द्वे इति नाम प्रकृते तदेव राजन्यबहुवचनद्वन्द्वेन्धकवृष्णिषु इत्यतः द्वन्द्वे इत्यनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति चानुवर्तते। सम्यक्। ततः तत्र सूत्रार्थः उच्यते। मूले द्रष्टव्यम्। आचार्योपसर्जनान्ते वासिनां द्वन्द्वे पूर्वपदं प्रकृत्या पूर्वपदं यद् वर्तते तत् प्रकृत्या भवति। अधुना भवद्भिः व्याख्यातुः एषा पङ्क्तिः अवगता स्यात्। सूत्रे षष्ठी बहुवचनस्य स्थाने प्रथमैकवचनं नाम षष्ठ्यर्थे प्रथमा वर्तते। तत्रापि बहुवचनषष्ठ्यर्थे प्रथमा वर्तते। व्यत्ययेन एषा व्यवस्था अवगन्तव्या भवति। अतः एव तत्र एवं रीत्या सूत्रार्थः उपलब्धो भवति। सम्यक् इत्यस्ति। तत्र एतत् पश्यामः। उदाहरणं पश्यामः।
पाणिनीयरौढीयाः पाणिनीयरौढीयाः तत्र व्याख्याता कथयति वृद्धाच्छः नाम प्रकृते पाणिनीय इति शब्दविषये तु वयं जानीमः पाणिनेः शिष्याः रूपं पूर्वं साधितमस्ति समीचीनं रौढी इति शब्दः भवति तस्मात् वृद्धाच्छः इत्यनेन छप् प्रत्ययः भवति सम्यक् रौढीशब्दात् व्याख्याता कथयति इयश्च इत्यणः न द्व्यचः प्राच्यभरतेषु इति निषेधात् नाम छप् प्रत्ययः एव भवति इति भावः रौढीयाः इत्यत्र मूले पश्यामः तत्र छस्वरेण मध्योदात्तौ एतौ नाम उभयत्रापि छप् प्रत्ययः अस्ति खलु पाणिनीय इत्यत्रापि वर्तते रौढीय इत्यत्रापि वर्तते अतः मध्योदात्तता अनयोः भवति अपि च द्वन्द्वः प्रकृते वर्तते नाम आचार्यवाचकः शब्दः उपसर्जनभूतः भवति यत्र एतादृशशिष्यवाचकेभ्यः शिष्यवाचकानां शब्दानां यः द्वन्द्वसमासः वर्तते तत्र पूर्वपदप्रकृतिस्वरत्वं भवति इति भावः एवं खलु इदानीं मुख्यार्थबोधः पाणिनीय इत्यनेन पाणिनेः शिष्याः इति भवन्ति रौढीय इत्यनेन रौढी कश्चन स्यात् तस्य शिष्यः इति बोधः जायते सम्यक् तेन प्रकृते किमुक्तम् आचार्यवाचिशब्दः उपसर्जनभूतः भवेत् नाम पाणिनेः अर्थबोधः अत्र प्राधान्येन भवति वा न खलु अथवा रौढेः अर्थबोधः प्राधान्येन भवति वा न खलु इति चिन्तयामि विशेषेण तु प्रत्युदाहरणे अत्र इतोपि स्पष्टता भविष्यति सम्यक् अतः प्रकृते तत्र उक्तं खलु मूले किं छस्वरेण मध्योदात्तौ एतौ नाम मध्योदात्तता अनयोः भवति इति भावः छस्वरेण अतः प्रकृते तत्र आद्युदात्तश्च एवं खलु नाम प्रत्ययस्य आदिः उदात्तः भवति तर्हि छस्थाने ई आदेशः भवति खलु अतः ईय इत्यत्र यः ईकारः वर्तते सः उदात्तः भवति अतः पाणिनीय नाम तत्र मध्ये क्वचित् आगत्य ईकारः उदात्तः भवति इति कृत्वा तत्र मध्योदात्तता इत्युक्तं रौढीय इत्यत्रापि तथैव सम्यक् एषा व्यवस्था जागरूकतया अवगन्तव्या तर्हि पाणिनीयरौढीया इत्यत्र तदेव समासस्य इत्यनेन अन्तोदात्तस्वरः प्राप्तः परन्तु प्रकृतसूत्रेण केन आचार्योपसर्जनान्तेवासी इत्यनेन सूत्रेण तत्र नाम पूर्वपदप्रकृतिस्वरत्वं भवति अतः नाम पाणिनीयरौढीया इत्यत्र नाम नकारात् परतः यः ईकारः सः उदात्तः भवति अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः भवति उदात्तादनुदात्तस्य स्वरितः इत्यनेन यकारोत्तरवर्ती यः अकारः ततः परतः रौ इत्यत्र यः औकारः तस्य स्वरितः भवति ततः एकश्रुतिः अत्र जायते नाम तत्र स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः एव अत्र भवति इति समीचीनं ततः अग्रे पश्यामः किं कथयति व्याख्यातारम् अनुसरामः सः किम् उक्तवान् आसीत् रौढीशब्दात् इयश्च इत्यणो न द्व्यचः प्राच्यभरतेषु इति निषेधात् नाम अण न भवति परन्तु वृद्धाच्छः इत्यनेन छ एव भवति इति अस्तु अग्रे किं कथयति द्वन्द्वविशेषणार्थमिति तत्र मूले किं कथयति आचार्योपसर्जनग्रहणं द्वन्द्वविशेषणम् इति मूले पाठः दृश्यते व्याख्याता तु कथयति द्वन्द्वविशेषणार्थं नाम आचार्योपसर्जनग्रहणं प्रकृते कुतः इति विचार्यते
व्याख्याता कथयति न त्वन्तेवासि विशेषणार्थं, नाम अन्तेवासि विशेषणार्थं नास्ति, परन्तु द्वन्द्वस्य विशेषणार्थं प्रकृते तत्र आचार्योपसर्जनग्रहणं कृतं वर्तते इति भावः। कथयति तस्य आचार्योपसर्जनत्व अव्यभिचारात् खलु, कस्य अन्तेवासि विशेषणार्थत्वस्य। किमर्थं पुनः द्वन्द्वविशेषणं विज्ञायते इत्याह सकलो द्वन्द्वः। किमर्थं किं कथयति, किमर्थं पुनः द्वन्द्वविशेषणं विज्ञायते इत्याह सकलो द्वन्द्वः इत्यादि। मूले पश्यन्तु, सकलो द्वन्द्वः आचार्योपसर्जनो न यथा विज्ञायेत, नाम सर्वोऽपि द्वन्द्वः आचार्योपसर्जनभूतः एव अत्र विज्ञायेत। तदर्थं प्रकृते द्वन्द्वोपसर्जन नाम आचार्योपसर्जनग्रहणं द्वन्द्वविशेषणत्वेनैव ग्राह्यम् इति भावः। ततः उक्तवान् किं, पाणिनीयदेवदत्तौ इति अस्ति, तेनेह न पाणिनीयदेवदत्तौ। अत्र सकलं द्वन्द्वं यद् वर्तते तत्र आचार्योपसर्जनत्वं नास्ति। पाणिनीयशब्दे आचार्योपसर्जनत्वं वर्तते, देवदत्तशब्दे आचार्योपसर्जनत्वं नास्ति खलु, वा न वा? नाम तत्र यथा पाणिनेः शिष्याः पाणिनीयाः, तत्र शिष्याणां मुख्यतया बोधः भवति, पाणिनेः प्रधानबोधः न भवति। एवमेव रौढीया इत्यत्र शिष्याणां प्राधान्येन बोधः भवति, कस्य रौढीयः अस्ति तस्य बोधः मुख्यतया न भवति, तस्य उपसर्जनत्वं तत्र भवति। एवं खलु। प्रकृते तु देवदत्त इति शब्दः यः वर्तते सः नाम तत्र आचार्योपसर्जनत्वं नास्ति खलु इति कृत्वा द्वन्द्वे आचार्योपसर्जन भूतं द्वन्द्वविशेषणत्वं न गम्यमानम् अस्ति इति कृत्वा प्रकृते पूर्वपदप्रकृतिस्वरः न भवति, अपि तु समासस्य इति अन्तोदात्तस्वरः एव भवति इति भावः। सम्यक्। अग्रे कथयति आचार्येति किं छान्दसवैयाकरणाः, सम्यक् इत्यस्ति। तर्हि तत्र पश्यामश्चेत् छान्दसाश्चेते वैयाकरणाः, व्याख्याता कथयति छन्दोधीते इत्यण श्रोत्रियश्छन्दोधीते इति तु न तत्र वा ग्रहणानुवृत्तेः। इदं छान्दसाः च वैयाकरणाः च इत्यत्र प्रकृते नाम आचार्यस्य चर्चा एव नास्ति। यद्यपि एते छान्दसाः वा वैयाकरणाः इति शिष्याः भवितुम् अर्हन्ति, परन्तु आचार्योपसर्जन लक्षणम् आचार्योपसर्जनत्वप्रसङ्गः यदि तत्र आनयाः तर्हि आचार्यः कश्चन भवेत् खलु। अत्र यथा पाणिनीयाः इत्यत्र मूलतः पाणिनिः इति आचार्यः भवति, रौढीयाः इत्यत्र मूलतः रौढिः इति कश्चन आचार्यः भवति। तथापि प्रकृते नाम तादृशः आचार्यः कोऽपि नास्ति इति कृत्वा पूर्वपदप्रकृतिस्वरः न भवति इति, परन्तु समासस्य इत्यनेन अन्तोदात्तस्वरः एव भवति इति भावः। ततः अन्तेवासीति किम्, आपिशलपाणिनीये शास्त्रे इति खलु उक्तं। नाम अन्तेवासी नाम अन्तेवासी वाचकत्वमपि तेषां शब्दानां भवेत् इति भावः। व्याख्याता किं कथयति पश्यन्तु, आपिशलस्य अपत्यम् आपिशलिः आचार्यः, सम्यक्, तेन प्रोक्तम् आपिशलम्, इयश्च इति अण, पाणिना प्रोक्तं पाणिनीयं, वृद्धाच्छः, एवं खलु। आपिशलञ्च पाणिनीयञ्च आपिशलपाणिनीये शास्त्रे, नाम द्वे शास्त्रे इति। अतः प्रकृते अन्तेवासी वाचकत्वमनयोः शब्दयोः नास्ति इति कृत्वा तत्र उभयोः अपि नाम अत्र यः समासः जातः वर्तते द्वन्द्वः, तत्र समासस्य इति अन्तोदात्तता एव भवति, पूर्वपदप्रकृतिस्वरः न भवति इति भावः। समीचीनम् इति अस्ति अत्र कश्चन विशेषः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति, कार्ता। मूलं पश्यामश्चेत् सूत्रं भवति
कार्तकौजपादयश्च इति। तत्र कार्तकौजपादयः प्रथमाविभक्तेः बहुवचनान्तं भवति, च इति अव्ययपदं भवति। कार्तकौजप आदिः येषान्ते कार्तकौजपादयः। अयं कश्चन गणः एव भवति। आदौ अत्र विग्रहं पश्यामः। कार्तकौजपादिः येषान्ते कार्तकौजपादयः बहुव्रीहि इत्युक्तं खलु। अस्तु, अनुवृत्तिविचारः। राजन्यबहुवचनद्वन्द्वेन्दकवृष्णीश्चु इत्यतः द्वन्द्वे इत्यनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। सम्यक्। तत्र कः सूत्रार्थः इति चेत् कार्तकौजपादिगणे पठिताः ये शब्दाः सन्ति द्वन्द्वसमासघटकभूताः, द्वन्द्वसमासयुक्ताः, तत्र पूर्वपदप्रकृतिस्वरत्वं भवति इति भावः। तर्हि प्रकृते उदाहरणानां दर्शनात् पूर्वं तस्मिन् गणे आचार्येण केषां शब्दानाम् अन्तर्भावः कृतः वर्तते इति गणपाठं सकृत् पश्यामः। तत्र कार्तकौजपौ एवं वा? आं, सत्यं। ततः सावर्णिमाण्डकेयौ, सावर्णिमाण्डूकेयौ, अवन्त्यश्मकाः, पैलश्यापर्णेयाः, कपिश्यापर्णेयाः, शैतिकाक्षपञ्चालेयाः, कटुकवाधूलेयाः, शाकलशुनकाः, शाकलशणकाः, शणकबाभ्रवाः, आर्चाभिमौद्गलाः, कुन्तिसुराष्ट्राः, चिन्तिसुराष्ट्राः, तण्डवतण्डाः, अविमत्तकामविद्धाः, बाभ्रवशालङ्कायनाः, बाभ्रवदानच्युताः, कठकालापाः, कठकौथुमाः, कौथुमलौकाक्षाः, स्त्रीकुमारं, मौदपैप्पलादाः, वत्सजरन्तः, सौश्रुतपार्थवाः, जरामृत्यु, याज्ञानुवाक्ये, एते शब्दाः अस्मिन् गणपाठे दृश्यन्ते। यथा अस्माकम् आरम्भादेव एषा परिपाटी अथवा नियमः अस्ति, यत्र यत्रापि पाणिनिरचितः गणपाठः अत्र आयाति, तं वयम् एकवारं पठामः। आं, तर्हि उदाहरणं पश्यामः। मूले कार्तकौजपौ इत्यस्ति उदाहरणं। व्याख्याता कथयति, कुर्भूमिः तत्र जाताः कुजाः तान् पाति इति कुजपः। कृतकुजपाभ्याम् अपत्ये अण। नाम कृतकुज, कृतशब्दः एकः, कुजप इति च शब्दः, ताभ्याम् अपत्यार्थके अण भवति। सम्यक्। तर्हि कृतशब्दात् अणिसति कार्त इति सिद्ध्यति, कुजप इत्यस्मात् अणिसति कौजप इति सिद्ध्यति। सम्यक्। द्वन्द्वे पूर्वपदं प्रकृत्या इत्युक्तं खलु। अथ प्रकृते द्वन्द्वः वर्तते। कार्त इत्यत्र प्रत्ययस्वरकारणात् तद् प्रत्ययः आद्युदात्तश्च, नाम सः तकारात् परतः अकारः यः अस्ति तस्य आद्युदात्तता भवति। नाम अन्तोदात्तः शब्दः सम्पद्यते, प्रत्ययः तु आद्युदात्तः एव। सम्यक्। अतः प्रकृते समासस्यति अन्तोदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण कार्तकौजपादयश्च इत्यनेन पूर्वपदप्रकृतिस्वरत्वमेव भवति। ततः अनुदात्तं पदमेकवर्जम्, उदात्तादनुदात्तस्य स्वरितः, स्वरितासंहितायाम् अनुदात्तानाम् इत्येते अन्ये च विधयः अत्र यथायथम् अवगन्तव्याः। सम्यक्। तत्र मूले किं कृतस्य इदं कुजपस्य इदम् इति अण्णन्तौ एतौ इति कृतशब्दविषये, कार्तशब्दविषये, कौजपशब्दविषये च उक्तवान्। भवतु नाम अग्रे अत्र उदाहरणं भवति।
सावर्णिः सावर्णिमाण्डूकेयौ व्याख्याता कथयति सावर्णि इयन्तः सम्यक् अतः इत् स्वरः भवति पूर्वपदप्रकृतिस्वरव्यवस्था अत्र पूर्वदेव अवगन्तव्या सावर्णिमाण्डूकेय अनयोः प्रकृते द्वन्द्वः भवति समासस्येति अन्तोदात्तस्वरः प्राप्तः भवति परन्तु पूर्वपदप्रकृतिस्वरः भवति आद्युदात्तता भवति इत्यादिर्नित्यम् इत्यनेन अतः सकारात् परतः यः आकारः अस्ति सः तत्र उदात्तः भवति ततः शेषनिघातः ततः उदात्तादनुदात्तस्य स्वरितः स्वरितात् संहितायाम् अनुदात्तानाम् इति च भवति व्याख्याता कथयति माण्डूकेयशब्दः ढक्चमण्डूकात् इति ढगन्तः समीचीनम् इति एतावानेव विशेषः अस्मिन् सूत्रे वर्तते अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः मङ्गलं कुर्मः मुनित्रयीन् नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहृदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तराम् एवञ्च समासस्वरप्रकरणस्यास्य सप्तमः एषः पाठः अस्माकं क्रमे सम्पन्नताङ्गतः नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः